विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमा गतिः अव्ययपुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः जानकी वल्लभ श्रीमान् अप्रमेय पराक्रमः सर्वशिवस्थाणुः भूतादिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभव प्रभुरीश्वरः स्वयंभू शम्भुरादित्या पुष्कराक्षो महास्वनः अनादिनिधनो दाता विधाता दातारुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो प्रभुः विश्वकर्मा मनुस्त्वष्टः सविष्टः सविरो ध्रुवः ईशान प्राण ज्येष्ठ श्रेष्ठ प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुरादर्शः कृतज्ञः कृतिरात्मवान् सुरेशः शरणं शर्मा विश्वरेता प्रजाभवः अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वाधिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः वसुर्वसुमना सत्या समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुः विश्वयोनिः अमृता शाश्वतः सान्हुः वरारोहो महातपः सर्वगः सर्वविद्वान्हुः विश्वक्सेनो जनार्दनः वेदो वेदविदं व्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहः चतुर्दंशः चतुर्भुजः ब्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्गजगादितः अनगो विजयो जयता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनप्रांशु अमोघः शुचिरुजितः अतीन्द्रः संगः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यसरा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमानमेयात्मा महादुदुक् महेश्वासो महीभता श्रीनिवाससुताङ्गतिः अनिरुद्धः महेश्वासो महीभता श्रीनिवासताङ्गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः मदिचित्तमनोहंस सुपानो भुजगोत्तमः हिरण्यनाभ सुतपाः पद्मनाभ प्रजापतिः अमृत्यो सर्वदुःखसिंहः सन्तातः सन्धिमान् स्थिरः अजो दुर्मर्शनः शास्त्रः विस्मृतात्मा सुरारिः गुरुर्गुरुतमो धामा सत्यः सत्यपराक्रमः निमिषो निमिषस्रग्वी वाचस्पतिरुदाररीः अग्रणीर्ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमुद्धा विश्वात्मा सहस्राक्षा सहस्रपात् आवत्तनो निवृत्तात्मा संवृत संप्रमर्दनः अहः संवत्तको वह्नि अनिरोधरणीधरः सुप्रसाद प्रसन्नात्मा विश्वदृग्विश्वभुग्विभुः सत्कार्ता सत्कृतः सारुजन्नुर्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्टः शिष्टकृच्छुचिः सिद्धार्थः सिद्धसंकल्पः सिद्धिरः सिद्धिसाधनः वृषा हि वृषभो विश्वो वृषपर्वा वृषाधरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः महिकुरूपो बृहद्रूपो क्षितिमिष्टप्रकाशनः ओजस्तेजोदितिधरः प्रकाशात्मा प्रतापनः शुद्धस्पष्टाक्षरो मन्त्रचन्द्रांशुर्भास्करद्युतिः
अमरांशोद्भवो भानु शशिबिन्दुश्रेश्वरः औषधं जगतस्येतु सत्यधर्मपराक्रमः भूतभव्यभवन्नारः पवनः पावनो नरः कमः कामवृत्कान्तः कामः कामप्रभुः युगादिकृद्युगावतो नैकमायो महासनः अदृष्टव्यक्तरूपस्य सहस्रजितनान्तजित् इष्टो विशिष्टशिष्टेष्टसिकन्दी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतप्रतितप्रारप्राररो वासवानुजः अपां निधिरधिष्ठानमप्रमत्तः प्रतिष्ठितः स्कन्दस्कन्दरोधुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानु आदिदेवः पुरन्दरः पद्मनाभोरविन्दाक्ष पद्मगर्भशरीरभृत् महद्विरुद्धवृत्तात्मा महाक्ष गरुडाध्वजः अतुलसरभोवीव समयगो हविर्हरिः सर्वलक्षणलक्षर्य लक्ष्मीवासवितज्जयः व्यवसाय व्यवस्थानुः संस्थानस्थानदो ध्रुवः परद्धि परमस्पष्टतुष्टपुष्टशुभेक्षरः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरशक्तिपतात् श्रेष्ठो धर्वविरुत्तमः वैकुण्ठपुरुषप्रारप्रारप्रदवः पृथुः हिरण्यगर्भशत्रुघ्नव्यक्तो वायुरधोक्षजः ऋतुसुदर्शनः कालः परवेष्टि परिग्रहः उग्रसंवत्सरो दक्षो विश्रवो विश्वदक्षिणः विस्तारस्तारस्तारुस्सप्तनस्तारदध्रुवः अर्धोऽनर्धो महाकोशो महाभोगो महाधनः अनिर्विन्नस्तविष्टो भूधर्मयूपो महामकः नक्षत्रनेमे नक्षत्री श्यामश्यामसमीहनः यज्ञैर्ज्यो महेज्यश्च क्रतुसत्रं सताङ्गतिः सर्वदर्शी निवृत्तात्मा सर्वज्ञानमुत्तमम् सुव्रतः सुमुखः सूक्ष्मः सुकुशः सुहृतः सुहृत् मनोहरो जितक्रोधो वीरबाहुर्महीधरः स्वापनास्वसो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सी रत्नगर्भो धनेश्वरः धर्मकृद्धर्मी सदक्षरमक्षरम् अविज्ञाता सहस्रांशु विधाता कृतलक्षणः गवस्सिने मे सत्त्वष्टः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवकृद्गुरुः उत्तरो गोपतिर्गोप्तज्ञानगम्यः पुरातनः शरीरभूतभृद्गोप्नः कपीन्द्रो भूरिदक्षिणः सोमपोमतपः सोमः पुरुजित् पुरुषोत्तमः विनयोजय सत्यचण्डो दशरसात्वताम्पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्बो निधिरनन्तात्मा महोदधिशयोऽन्तकः अजो महः स्वाभव्यो जितमित्रप्रमोदनः आनन्दनो नन्द सत्यधर्मत्रिविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदिनीपति त्रिपादस्त्रिसद्यक्ष महास्त्रिंग कृतान्तकृत महावराहो गोविन्द सुषेण कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेदस्वेङ्गोजितकृष्णो धीरसङ्कर्षणोच्युतः वरुणो वारुणो वृक्षपुष्कलाक्षो महामनः भगवान् भगवानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्य पुष्कराक्षो महास्वनः त्रिसाम निर्वनं भेषजं विशकर संज्ञसत्कृच्चमसन्तो निष्ठशान्तिपरायणं शुभाङ्गा शान्तिरश्विष्ट कुमुरस्कुवलेशयः गोहितो गोपतिर्गोप्त वृषभक्ष पुरुषप्रियः हनिवद्दीन वृत्तात्मा संक्षेप क्षेमकृच्छिवः श्रीवत्सवक्षः श्रीवस श्रीवती श्रीमतांवरः. Please like, share and subscribe to my channel. Thank you. See you on next video.